ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः ताम् आवह जातवेदो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अस्तु पूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुभवे श्रीमादेवी जुषतां कां सुस्मितां हिरण्यप्रकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपवै श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां ऋणे आदित्यवर्णे तपसोधि जातो वनस्पतियस्तवृक्षोऽथ बिल्वः तस्य फलानि तपसा नोदन्तु मायान्तरायाश्च बाह्या लक्ष्मी उपेतु मां देवसखः कीर्तिश्च मनिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासाम्लां ज्येष्ठां लक्ष्मीं नास्याम्यहम् अभूतिं समृद्धिं च सर्वां निर्नुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करिष्यिनीं ईश्वरीं सर्वभूतानां तामिहोपवै श्रियं मनसः काममाकोतिं वाचा सत्यमसीमहि पशूनां रूपमन्यस्य मयि श्रीश्रयतां यश कर्दमेन प्रजाभूता मयि संभव कर्दमा श्रियं वासे मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्लितवस मे गृहे निजदेवीं मातरं श्रियं वासे मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यः कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो स्वान् विन्देयं पुरुषानहम् यः शुचिप्रयतो भूत्वा जुहुयादाजमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अस्तु पूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपवै श्रीमादेवी जुषतां कां सुस्मितां हिरण्यप्रकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपवै श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां ऋणे आदित्यवर्णे तपसोधि जातो वनस्पतियस्तवृक्षोऽथ बिल्वः तस्य फलानि तपसा नोदन्तु मायान्तरायाश्च बाह्या लक्ष्मी उपेतु मां देवसखः कीर्तिश्च मनिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासाम्लां ज्येष्ठां लक्ष्मीं नास्याम्यहम् अभूतिं समृद्धिं च सर्वां निर्नुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करिष्यिनीं ईश्वरीं सर्वभूतानां तामिहोपवै श्रियं मनसः काममाकुतिं वाचा सत्यमसीमहि पशूनां रूपमन्यस्य मयि श्रीश्रयतां यश कर्दमेन प्रजाभूता मयि संभव कर्दमा श्रियं वासे मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्लितवस मे गृहे निजदेवीं मातरं श्रियं वासे मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यः कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो स्वान् विन्देयं पुरुषानहम् यः शुचिप्रयतो भूत्वा जुहुयादाजमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अस्तु पूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपवै श्रीमादेवी जुषतां कां सुस्मितां हिरण्यप्रकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्म
पद्मवर्णां तामिहोपवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवी जुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मे तां त्वां ऋणे आदित्यवर्णे तपसोधि जातो वनस्पतियस्तवृक्षोऽथ बिल्वः तस्य फलानि तपसा नोदन्तु मायान्तरायाश्च बाह्या अलक्ष्मी उपेतु मां देवसखः कीर्तिश्च मनिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासाम्लां ज्येष्ठां लक्ष्मीं नास्याम्यहम् अभूतिं समृद्धिं च सर्वां निर्नुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीसिनीम् ईश्वरीं सर्वभूतानां तामिहोपवये श्रियं मनसः काममाकोतिं वाचः सत्यमसीमहि पशूनां रूपमन्यस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमः श्रियं वसे मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्लितवस मे गृहे नीचदेवीं मातरं श्रियं वासे मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो स्वान् विन्देयं पुरुषानहं यः शुचिप्रेतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादिप्रबोधिनीं श्रियं देवीमुपवये शिर्मादेवी जुषतां कांसस्मितां हिरण्यप्रकारां मार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मे तां त्वां ऋणे आदित्यवर्णे तपसोधि जातो वनस्पतियस्तवृक्षोऽथ बिल्वः तस्य फलानि तपसा नोदन्तु मायान्तरायाश्च बाह्या अलक्ष्मी उपेतु मां देवसखः कीर्तिश्च मनिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासाम्लां ज्येष्ठां लक्ष्मीं नास्याम्यहम् अभूतिं समृद्धिं च सर्वां निर्नुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपवये श्रियं मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्यस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासे मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिक्लितवस मे गृहे नीचदेवीं मातरं श्रियं वासे मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो स्वान् विन्देयं पुरुषानहं यः शुचिप्रेतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादिप्रबोधिनीं श्रियं देवीमुपवये शिर्मादेवी जुषतां कामसुस्मितां हिरण्यप्रकारां मार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टां
जुष्टामुदारां तां पद्मिनीमिं शरणमहं प्रपद्ये अलक्ष्मीर्मेनस्यतां त्वां ऋणे आदित्यवर्णे तपसोऽधि जातो वनस्पतियस्तवृक्षोऽथ बिल्वः तस्य फलानि तपसा नोदन्तु मायान्तरायाश्च बाह्या अलक्ष्मी उपेतो मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासां लां ज्येष्ठां लक्ष्मीं नास्याम्यहम् अभूतिं समृद्धिं च सर्वां निर्नुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करिसिनीम् ईश्वरीं सर्वभूतानां तामिहोपवये श्रियं मनसा काममाकोतिं वाचा सत्यमसीमहि पशूनां रूपमन्यस्य मयि श्रीश्रतां यश कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वसे मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्लितवस्मे गृहे नीचदेवीं मातरं श्रियं वसे मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावह तां महावह जातवेदो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो स्वान् विन्देयं पुरुषानहं यः शुचिप्रतो भूत्वा जुहुयादाजमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावह तां महावह जातवेदो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाथप्रबोधिनीं श्रियं देवीमुपवये शिर्मा देवी जुषतां कांसोस्मितां हिरण्यप्रकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमिं शरणमहं प्रपद्ये अलक्ष्मीर्मेनस्यतां त्वां ऋणे आदित्यवर्णे तपसोऽधि जातो वनस्पतियस्तवृक्षोऽथ बिल्वः तस्य फलानि तपसा नोदन्तु मायान्तरायाश्च बाह्या अलक्ष्मी उपेतो मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासां लां ज्येष्ठां लक्ष्मीं नास्याम्यहम् अभूतिं समृद्धिं च सर्वां निर्नुद मे गृहात् गन्धद्वारा दुराधर्षां नित्यपुष्टां करिसिनीम् ईश्वरीं सर्वभूतानां तामिहोपवये श्रियं मनसा काममाकोतिं वाचा सत्यमसीमहि पशूनां रूपमन्यस्य मयि श्रीश्रतां यश कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वसे मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्लितवस्मे गृहे नीचदेवीं मातरं श्रियं वसे मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावह तां महावह जातवेदो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो स्वान् विन्देयं पुरुषानहं यः शुचिप्रतो भूत्वा जुहुयादाजमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावह तां महावह जातवेदो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाथप्रबोधिनीं श्रियं देवीमुपवये शिर्मा देवी जुषतां कांसोस्मितां हिरण्यप्रकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमिं शरणमहं प्रपद्ये अलक्ष्मीर्मेनस्यतां त्वां ऋणे आदित्यवर्णे तपसोऽधि जातो वनस्पतियस्तवृक्षोऽथ बिल्वः तस्य फलानि तपसा नोदन्तु मायान्तरायाश्च बाह्या अलक्ष्मी उपेतो मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे
क्षुत्पिपासाम्लां ज्येष्ठां लक्ष्मीं नास्याम्यहम् अभूतिं समृद्धिं च सर्वां निर्नुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करिष्यिनीं ईश्वरीं सर्वभूतानां तामिहोपवये श्रियं। मनसा काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्यस्य मयि श्रीश्रयतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासे मे कुले मातरं पद्ममालिनीम्। आपसृजन्तु स्निग्धानि चिक्लितवस्मे गृहे नीचदेवीं मातरं श्रियं वासे मे कुले। आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह। आर्द्रां यःकर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावह। तां मावह जातवेदो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो स्वान् विन्देयं पुरुषानहम्। यः शुचिप्रयतो भूत्वा जुहुयादाजमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह। तां मावह जातवेदो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपवये शिर्मादेवी जुषतां। कामसुस्मितां हिरण्यप्रकारां आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपवये श्रियं। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमिं शरणमहं प्रपद्ये अलक्ष्मीर्मेनस्य तां त्वां ऋणे। आदित्यवर्णे तपसोधि जातो वनस्पतिस्तवृक्षोऽथ बिल्वः तस्य फलानि तपसा नोदन्तु मायान्तरायाश्च बाह्या अलक्ष्मी। उपेतु मां देवसखः कीर्तिश्च मनिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपासाम्लां ज्येष्ठां लक्ष्मीं नास्याम्यहम् अभूतिं समृद्धिं च सर्वां निर्नुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करिष्यिनीं ईश्वरीं सर्वभूतानां तामिहोपवये श्रियं। मनसा काममाकुतिं वाचा सत्यमसीमहि पशूनां रूपमन्यस्य मयि श्रीश्रयतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासे मे कुले मातरं पद्ममालिनीम्। आपसृजन्तु स्निग्धानि चिक्लितवस्मे गृहे नीचदेवीं मातरं श्रियं वासे मे कुले। आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह। आर्द्रां यःकर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावह। तां मावह जातवेदो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो स्वान् विन्देयं पुरुषानहम्। यः शुचिप्रयतो भूत्वा जुहुयादाजमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह। तां मावह जातवेदो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपवये शिर्मादेवी जुषतां। कामसुस्मितां हिरण्यप्रकारां आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपवये श्रियं। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमिं शरणमहं प्रपद्ये अलक्ष्मीर्मेनस्य तां त्वां ऋणे। आदित्यवर्णे तपसोधि जातो वनस्पतिस्तवृक्षोऽथ बिल्वः तस्य फलानि तपसा नोदन्तु मायान्तरायाश्च बाह्या अलक्ष्मी। उपेतु मां देवसखः कीर्तिश्च मनिना सह प्रादुर्भूतोऽस्मि राष्ट्रे अस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपासाम्लां ज्येष्ठां लक्ष्मीं नास्याम्यहम् अभूतिं समृद्धिं च सर्वां निर्नुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करिष्यिनीं ईश्वरीं सर्वभूतानां तामिहोपवये श्रियं। मनसा काममाकुतिं वाचा सत्यमसीमहि पशूनां रूपमन्यस्य मयि श्रीश्रयतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासे मे कुले
मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्लितवस्मे गृहे नीचदेवीं मातरं श्रियं वासे मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रामिरन्मयीं लक्ष्मीं जातवेदो मावह आर्द्रां यकर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यामिरन्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमन्पगामिनीं यस्यामिरण्यं प्रभूतं गावो दास्यो स्वान् विन्देयं पुरुषानहं यः शुचिप्रतो भूत्वा जुहुयादाचमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं विन्देयं गामस्त्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपवये सिरुमादेवी जुसतां कामसुस्मितां हिरण्प्रकारां आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमिं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां ऋणे आदित्यवर्णे तपसोधि जातो वनस्पतियस्तवृक्षोऽथ बिल्वः तस्य फलानि तपसा नोदन्तु मायान्तरायाश्च बाह्या अलक्ष्मी उपेतु मां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासाम्लां ज्येष्ठां लक्ष्मीं नास्याम्यहम् अपूतिं समृद्धिं च सर्वां निर्नुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करिसिनीम् ईश्वरीं सर्वभूतानां तामिहोपवये श्रियं मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्यस्य मयि श्रीश्रयतां यश कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासे मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्लितवस्मे गृहे नीचदेवीं मातरं श्रियं वासे मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह आर्द्रां यकर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो स्वान् विन्देयं पुरुषानहं यः शुचिप्रतो भूत्वा जुहुयादाचमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं विन्देयं गामस्त्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपवये सिरुमादेवी जुसतां कामसुस्मितां हिरण्यप्रकारां आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमिं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां ऋणे आदित्यवर्णे तपसोधि जातो वनस्पतियस्तवृक्षोऽथ बिल्वः तस्य फलानि तपसा नोदन्तु मायान्तरायाश्च बाह्या अलक्ष्मी उपेतु मां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासाम्लां ज्येष्ठां लक्ष्मीं नास्याम्यहम् अभूतिं समृद्धिं च सर्वां निर्नुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करिसिनीम् ईश्वरीं सर्वभूतानां तामिहोपवये श्रियं मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्यस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासे मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्लितवस्मे गृहे नीचदेवीं मातरं श्रियं वासे मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह आर्द्रां यकर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो स्वान् विन्देयं पुरुषानहं यः शुचिप्रतो भूत्वा जुहुयादाचमन्वहं सूक्तं पञ्च
च दशर्चं च श्रीकामः सततं जपेत्।